प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् तानेकदा समभरद्ददेतदोमिति ॐ नमो नारायणायेति मन्त्रोपासकः तदिदं परं पुण्डरीकं विज्ञानघनं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो कारणरूपमकारवरं ब्रह्मो सायमधीयानो दिवसकृतं पावं नाशयति तन्नो मित्रः शं वरुणः शन्नो भवद्वर्धमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि सन्तानः इत्युक्तस्येक्षाध्यायः सह नौ यशः सह नौ ब्रह्मवर्चसम् अथातः सगुंहिताया उपनिषदं व्याख्यायित्यदिच्छोतिषम् अथातिविद्यम् आचार्यपूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यधिविद्यम् अथाधिप्रथम् माथापूर्वरूपम् इतोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रथम् अथाध्यात्मम् अदराहनुः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिज्ञाख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतान् सम्बभूव देवि तन्वाना कुर्वाणा चीरमात्मनः वासापुंसिमभगावश्च अन्नपाने च सर्वदा प्रमायन्तो ब्रह्मचारिणः स्वाहा समायन्तो ब्रह्मचारिणः स्वाहा समायन्तो ब्रह्मचारिणः स्वाहा यशोचने साधि स्वाहा श्रेयान्वस्य सोऽसाधि स्वाहा सन्तापघप्रविशाधि स्वाहा समापघप्रविमुहस्मै तां चतुर्थीं माहासमस्य प्रवेदयते मह इति तद्ब्रह्म स आत्मा अन्धान्यन्या देवताः पूर्यादित्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते पूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः वह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि वह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते पूरिति वै बाणः भुवनित्यबाणः सुवनिजव्यानः वह इत्यन्नम् तस्मै देवा बलिमा वहन्ति स य एषोत्तरहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इवा फलम्भते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते यपोह्यशीर्षदिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति
प्रकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मन आनन्दं शान्तिसमृद्धमृतम् इति प्राचीनयोग्यो वास्व पृथिव्यन्तरिक्षं योर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधजो मनो वाक्त्वग् पक्षर्ममहकुं सर्गस्थाभास्ति मध्य एतदधिविधाय ऋषिरवोचत् पाङ्कं इदगं सर्वं पाङ्केनैव पाङ्कग्स्पृणोतीति ओमिति ब्रह्म ओमिति जगं सर्वम् ओमित्येतदनकृतिः स्मवा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि च गुंसन्ति ओमित्यध्वर्युः प्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणप्रभक्षन्नाह ब्रह्मोपाप्नुवानीति ब्रह्मैवोपाप्नोति शीतलः तप इति तपो नित्यपौरुषिष्टिः स्वाध्यायप्रवचने ये वेदि नाको मौद्गल्यः तद्धितपस्तद्धितपः अहं वृक्षस्य देरिव कीर्तिपृषान्मा प्रमदः आचार्याय प्रियं तनमाहत्य प्रजातन्तुं मा व्यवत्सेत्सीः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं गूढ्येन्न प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवविधि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मत्श्रेयागुंसो अश्रद्धया ध्येयं सृजा ध्येयं सृजा ध्येयं विजा ध्येयं संविदा ध्येयम् अत यदि ते कर्म विचिकित्सामावृत्त विचिकित्सास्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् प्रथमवादिशं सत्यमवादिशं तन्मामावीद तद्भक्तारमावीद आवीन्माम् आवीद्भक्तारम् ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहं भूतः आकाशात् वायुः वायोरग्निः अग्नेरावः अद्य पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः समाजेश पुरुषोन्नरसमरः तस्यैदमेव शिरः तस्यैदमेव शिरः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगश्रिताः अतो अन्नेनैव जीवन्ति अतैनदपि यन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्येन वर्धन्ति अद्यतेति च भूतानि तस्मादन्नं तदुच्यते इति तस्मादन्नरसमजात् अन्योन्तर आत्मा प्राणमयः तेनैष पूर्णः समाजेश पुरुषविदजेव तस्य पुरुषविधता स आत्मा पृथिवीमुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्याः पशवश्चये
प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् प्राणे तस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः समाजेश पुरुषविदजेव तस्य पुरुषविधता अन्वयं पुरुषविदः तस्य यजुरेव शिरः हृद्दक्षिणः पक्षः समाजो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न विभेदि कदाचनेति तस्यैष एव शारीरज्ञानमयः तेनैष पूर्णः समाजेश पुरुषविदजेव तस्य पुरुषविधताम् अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः रथं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मपः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानैर्यज्ञन्नुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समुष्टुदयति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् प्राणे तस्माद् विज्ञानमयात् विदजेव तस्य पुरुषविधताम् अन्वयं पुरुषविदः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्यन्तमेनन्ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अदातो न प्रश्नाः उत विद्वानमुं लोकं वेद्य कश्चन गच्छति आहो विद्वानमुं लोकं वेद्य कश्चित् समश्नुता वो शोकामयतां बहुश्यां तदानेजेति शतपोतप्यता शतवस्तप्त्वा जगुं सर्वमसृजता यदिदं किञ्च तत्सृष्ट्वा असद्वा इदमग्रासीत् ततो वै स्मृतजायत तदात्मानग्रस्वयमकुरुथ तस्मात् तत्सुहृदमुच्यत इति यद्वै तत्सुहृदं रसो वैसः रसगृह्येवायं लब्ध्वानन्दे भवति को ह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दजाति यदा ह्येवैषयेति स्मरन्नादृश्ये निरस्ते निलयनञ्च निलयने वयं प्रतिष्ठां विन्धते तदप्येष श्लोको भवति भीषास्मात् भातः पवते वेषोदेति सूर्यः ईशास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चमदिति शैषानन्दस्य मीमांसा भवति युगं पृथिवी सर्वस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतं मानुष आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य शाखावः तस्य ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य शाखावः तस्य ते ये शतं देवगन्धर्वाणामानन्दाः स एकः कर्मदेवानामानन्दः ये कर्मणा देवानभिनन्ति श्रोत्रियस्य शाखावः तस्य ये ये शतं कर्मदेवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य शाखावः तस्य ये ये शतं देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य शाखावः तस्य ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य शाखावः तस्य
स यश्चायं पुरुषे यश्चासावादित्ये स एकः स एवं विद् अस्मान् लोकाः प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमानन्दमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति यतो वाचो विवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति एतगुं हवावन तपति किमहगुं साधुना करवम् किमहं पापमकरवमिति स य एवं विद्वानेते आत्मानग्स्पृणते उपेह्य वैषयेते आत्मानग्स्पृणते य एवं वेद इत्युपनिषत् सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ नमो ब्रह्मणे नमो अस्त्रघ्नजे नमः प्रतिज्ञे नमो ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 ॐ नमो वाचे जातोदिता जातानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रगृभ्यो मन्त्रपदिभ्यो मामृषयो मन्त्रकृतो मन्त्रपदयः पराधर्माहं ऋषीन् मन्त्रकृतो मन्त्रपदीन् पराधां वैश्वदेवीं वाचमुद्यासकं शिवामदस्तां जुष्टां देवेभ्यः शर्म मे द्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तमो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृणमुपस्तरणं मे प्रजायै पशूनां भूजादुपस्तरणमहं प्रजायै पशूनां भूजादं प्राणापानो मृत्योर्मापादम् प्राणापानो मामाहादिष्टं मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुमदिष्यामि मधुमतीं देवे ॐ शन्नो मित्रः शं वरुणः शन्नो भवद्वर्धमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि ॐ शान्तिः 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 शिक्षां व्यापसन्तानः इत्युक्तः शिक्षाध्यायः सह नौ यशः सह नौ ब्रह्मवर्चसम् अथातः सगुंहिताया उपनिषदं व्याख्यास्यामः यदिच्छोदिशम् अथातिविध्यम् आचार्यः पूर्वगुं सन्धानम् इत्यधिविध्यम् सन्धिः प्रजननगुं सन्धानम् इत्यधिप्रथम्
चित्स्मह्यवास्तस्य भूजाद्योऽस्मान् वेष्टिजं च भजन् विस्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूजास्ममा प्रतिष्ठाजा चित्स्मभजन् विस्मः आवादवाहि भेषजं विवादवाहि यद्रमः त्वगुं हि विश्ववेषजो देवानां दूत ईयसे द्वाविमौ वादौ वाद आसं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरं बृहदग्नजः पर्वताश्च जजाभात स्वस्तिमान्तजा स्वस्त्या स्वस्ति मानसानि प्राणापानो मृत्योर्मावातं प्राणापानौ मामाहाशिष्टं मजिमेधां मजिप्रजा वैयज्ञस्तेजोमश्वानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामान्दामदितिस्सिन्धुः पृथिवी उतद्यौः गजानश्चित्र आपचामि वेषजं सुमित्राण आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूजासर्जोऽस्मान् वेष्टिजं च भजन् विस्मः आपोहिष्टामजोपवस्थानवूर्ध्वे ददातन महेरना यक्षसे गोवश्योतमोदनस्तस्य भाजयतेनः गणीरिव मातरः शान्ता साक्षिणा शान्ता सामे शान्ता सुजगुं शमयतु अन्तरिक्षगुं शान्तं दद्वायुना शान्तं तन्मे शान्तगुं सुजगुं शमयतु द्यौः पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरावः शान्तिरोषधयः शान्तिर्मे अस्तु शान्तिः तजाहकुं शान्त्या सर्वशान्त्या वह्यं विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये हस्रेश्चर्मश्चेथा निवोत्तिष्ठन्तु मनोत्तिष्ठन्तु मामासुंसेश्चक्रेः शिशुः उदाजुषा स्वाजुषो दोषधीनागुं रथेनो शुक्रमुच्चरथे पश्येम शरदश्चतं जीवेम शरदश्चतं नन्दाम शरदश्चतं मोचदम् जोक्षसूर्यं कृषे यौदगान् महतोर्नभात् विभ्रातमानस्तरिरस्य वद्यात् समावृषभूलो हि राक्षसः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो नित्यं त्वं सत्यत्रयात्मकः स्वायो विनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं ब्रह्मस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वस्वरो गजेन्द्रगणाधिपतिन्द्रनतोऽस्मि विनायकहस्तिमुखं सुरसुरगणपति सुन्दरकेशं हृदि गणपति यज्ञसमानं भव गणपति भद्रशरीरं जय गणपति पादनमस्ते गजमुखवक्त्रं गिरि